Atmavireshwar is located at Sindhya Ghat in Varanasi, is also called as Panchamudra Peet. According to scriptures, the soul of Sri Kasi Vishwanath resides in this Shivling. Kasi Kand mentions the importance of puja or archana of Atmavireshwar for being blessed with a child. It is said Vivekananda's mother Bhuvaneshwari Devi offered prayers to Atmavireshwar and prayed for a son. Later, she gave birth to Narendranath, in later days called as Swami Vivekananda. According to Lord Shiva, a person who performs puja, abhishek and archana of Vireshwar Ling attains all sorts of happiness, prosperity and success. According to Kashikan chapter 83, a person who performs puja of Vireshwar gets the benefits of doing puja of 3 crore lingas. And Kashikan chapter 11 says that performing puja in this temple is beneficial to childless couples. Chaturdasi is the best tithi for offering puja at Atmavireshwar temple. Let's have a blissful aarti of Atmavireshwar. व्याधर्मोत्तरीयन्दवरेण्यमभयप्रदम् कमण्डलवक्षसोत्थानाधारिणम् शूलपानिनम् ज्वलन्तम् पिङ्गलजटाशिखामध्योतधारिणम् वृषस्कन्धसमालोढम् उपादेहार्थधारिणम् अमृतेनात्मदम् शान्तम् दिव्यभोगसमन्वितम् दिग्देवता समायुक्तं सुरासुरनमस्कृतं नित्यं दशाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापि नमीशानं रुद्रं मे विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः आदितयेव दीर्थे स्नात्वा उदेत्य शुचिः रजतो ब्रह्मचारी शुक्रभासा देवाभिमुखस्थित्वा आत्मनिदेवता स्थापयेत् प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु वाक्वो इन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु आसिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यो तिष्ठेता कर्णयोरश्विनौ तिष्ठेता प्रभाते रुद्रास्तिष्ठन्तु मूर्ध्नादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु उरदशूरे तिष्ठतु पार्श्वजो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिस्सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु सर्वे शृङ्गे सर्वा देवता यथा स्थानम् तिष्ठन्तु मातुम् रक्षन्तु अग्निर्मे वाचिश्रितः वा हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि चन्द्रमा मे मनसि श्रितः
मनोहृदये हृदयं व्रजे अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे सुता श्रोत्रगुं हृदये हृदयं व्रजे अहमृते वन्दौपरजनाथकुमारी जो नमः शंकराय
जमयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कौल्याय च नमः पार्याय च भार्याय च नमः प्रदननाय चोत्तरणाय च नमः आधार्याय च भार्याय च नमः शस्याय च कैन्याय च नमः सिखत्याय च प्रभात्याय च नमः जन्याय च प्रपच्याय च नमः त्रिगुंशिनाय च क्षयनाय च नमः कपर्दिने च पुनस्तये च नमो गोत्याय च कृष्याय च नमस्तव्याय च गेह्याय च नमः कात्याय च गर्भरेखाय च नमो हृदयाय च निवेश्याय च नमः पागं भव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोक्याय दौलभ्याय च नमः भूम्याय च सोम्याय च नमः पण्याय च पर्णशत्याय च नमो गुरमानाय च विघ्नदे च नमः आक्षिदे च प्रक्षिदे च नमो वक्षिदिगेभ्यो देवानागुम्हृदये नो नमो विच्छेदगे नो नमो विचिह्नगे नो नमः आनलहरे नो नमः मीभक्तेभ्यः हंसस्पते दरिद्रन्नीलोहितः येषां पुरुषाणां येषां पशूनां